लिब्रियोफिस इम्प्रेस् प्रस्तुतेः दर्शनम् इत्यस्मिन् पाठे स्वागतम्। पाठेऽस्मिन् पठामः व्यू पर्यायान्, तत् उपयोगान्, मास्टर् पर्णानि च। अत्र वयं GNU लिनक्स लिब्रियोफिस सम्पुट संस्करणं 334 च उपयुञ्ज्महे। प्रथमम् अस्माकं सैम्पल इम्प्रेस् प्रस्तुतिम् उद्घाटयामः। लिब्रियोफिस इम्प्रेस् मध्ये बहवः व्यू पर्यायाः सन्ति ये सम्यक् प्रस्तुतिं निर्मातुं भवन्तम् उपकुर्वन्ति। यदा भवान् लिब्रियोफिस इम्प्रेस् आरभते तदा उत्सर्गेण इदम् इत्थं दृश्यते। इदं नॉर्मल व्यू इति उच्यते। प्रस्तुतिः अन्यस्मिन् व्यू मध्ये अस्ति चेत् पुनः नॉर्मल व्यू प्रति आगन्तुं नॉर्मल tab नुदतु अथवा व्यू तथा च नॉर्मल नुदतु। नॉर्मल व्यू मध्ये अवसर्पिणी निर्मातुं सम्पादयितुं च शक्या। यथा वयम् अवसर्पिणीनां परिकल्पनां परिवर्तयितुं शक्नुमः। एतत् कर्तुं ओवरव्यू नाम्नः अवसर्पिणीं प्रति गच्छतु। दक्षिणे टास्क्स् फलके मास्टर् पेजेस् विभागे यूज्ड् इन् थिस् प्रेजेन्टेशन् मध्ये अवसर्पिणी परिकल्पना PRS स्ट्राटेजी इति स्वरूपे भवति। अस्य अन्तः वयं रिसेंटली यूज्ड् अवेलेबल फोर उसे चेति अवसर्पिणी परिकल्पने द्रष्टुं शक्नुमः। द्वयोः एकां नुदतु। वर्कस्पेस फलके अवसर्पिणी परिकल्पनायां परिवर्तनं लक्षयतु। पश्यतु, अवसर्पिणी परिकल्पना परिवर्तनं कियत् सरलं ननु। भवान् अवसर्पिणीनां कृते पार्श्वभूमित्वेन निर्मितां परिकल्पनाम् अपि योक्तुं शक्नोति। अग्रे वयं आउटलाइन् व्यू पश्यामः। व्यू तथा च आउटलाइन् नुदित्वा आउटलाइन् tab नुदित्वा वा एतत् व्यू प्रति गन्तुं शक्यम्। अस्मिन् व्यू मध्ये भवान् पश्यति यत् अवसर्पिण्यः एकस्याः अधः एकाम् इति रचितुं शक्याः सामग्री तालिका इव। इमानि अत्र अवसर्पिणी शीर्षकाणि सन्ति। लक्षयतु यत् ओवरव्यू इति अवसर्पिणी शीर्षकं प्रकाशते। यतो हि यदा वयं आउटलाइन् tab चितवन्तः तदा वयं ओवरव्यू अवसर्पिण्याम् आस्म। भवान् पश्यति यत् इमानि चित्रकाणि बुलेट पॉइंट आकारकाणि सन्ति। यदा भवान् एषां चित्रकाणाम् उपरि परिसर्पति तदा कर्सर हस्ते परिवर्तते। वयम् अवसर्पिण्याम् एव एताः पङ्क्तीः उपरि अधः अन्यत्र वा नीत्वा परिवर्तनं कर्तुं शक्नुमः। Ctrl Z च नुदित्वा इमानि परिवर्तनानि अपाकुर्मः, येन अस्माकं प्रस्तुतिः तस्याः मूलप्रारूपे आविर्भवेत्। अवसर्पिणीः परिवर्तयितुं वयं स्लाइड् सॉर्टर् व्यू उपयुञ्ज्महे। व्यू तथा च स्लाइड् सॉर्टर् नुदित्वा स्लाइड् सॉर्टर् tab नुदित्वा वा वयं स्लाइड् सॉर्टर् व्यू प्राप्तुं शक्नुमः। यथावश्यकम् अवसर्पिणीः वर्गीकर्तुम् इदं व्यू उपयुक्तमस्ति। यथा नवम दशमौ अवसर्पिणी क्रमाङ्कौ विपर्यस्तुम् अवसर्पिणी क्रमाङ्कं दशमं नुदतु। नवमात् अवसर्पिणी क्रमाङ्कात् पूर्वस्मिन् स्थाने च तां कर्षतु। अधुना मूषकपिञ्जं त्यजतु। अवसर्पिण्यौ विपर्यस्ते नोट्स् व्यू मध्ये भवान् टीपां लेखितुं शक्नोति या प्रस्तुतिसमये भवन्तम् उपकरिष्यति। नोट्स् व्यू प्रति गन्तुं व्यू ततश्च नोट्स् पेज नुदतु। भवान् नोट्स् tab अपि नुदितुं शक्नोति। अवसर्पिणी फलकात् डेवलपमेंट उप् टु प्रेजेन्ट अवसर्पिणीं चिनोतु। टीपा भागे किञ्चित् टङ्कयतु। यदा भवतः अवसर्पिण्यः प्रक्षेपकयन्त्रे दृश्येयुः तथापि तदा भवान् पटले टीपाः द्रष्टुं शक्नुयात्, किन्तु भवतः श्रोतारः न। अधुना नॉर्मल tab नुदतु। वयं दक्षिणे टास्क्स् फलके लेआउट विभागे प्रस्तुतेः प्रारूपं परिवर्तयितुं शक्नुमः। टास्क्स् फलकं दर्शयितुं गोपयितुं वा व्यू तथा च टास्क पेन् नुदतु। इदं टास्क फलकं दर्शयेत्, गोपयेत् वा। अवसर्पिण्याः रचनां परिवर्तयितुं लेआउट सेक्शन उपयुञ्ज्महे। डेवलपमेंट उप् टु प्रेजेन्ट नाम्नः अवसर्पिणीं चिनोतु। लेआउट सेक्शन तः कन्टेन्ट् ओवर कन्टेन्ट् शीर्षकं चिनोतु। इदम् अवसर्पिण्याः रचनां परिवर्तयति। अत्र असौ पाठः समाप्यते। अस्माभिः पठितं संक्षेपेण व्यू पर्यायाः, तत् उपयोगाः, मास्टर् पर्णानि च। व्यापकपरीक्षा। नूतन प्रस्तुतिं निर्मातु।
असित नीलवर्ण पार्श्वभूमियुतं आनीलशीर्षक क्षेत्रयुतं च मास्टर् निर्मातु। अधस्तनसंधाने उपलब्धं चलच्चित्रं पश्यतु। इदं स्पोकेन ट्यूटोरियल् प्रकल्पं संक्षेपयति। यदि भवत्सविधे उत्तमं बैण्डविड्थ नास्ति तर्हि अवारोप्य तद् द्रष्टुं शक्यम्। स्पोकेन ट्यूटोरियल् गणः स्पोकेन ट्यूटोरियल्स् उपयुज्य कार्यशालाः आयोजयति। ऑनलाइन् परीक्षाम् उत्तीर्णेभ्यः प्रमाणपत्रमपि ददाति। कृपया अधिकज्ञानार्थं contact@spoken-tutorial.org सम्पर्कं करोतु। स्पोकेन ट्यूटोरियल् इति तल्क् तो a टीचर प्रकल्पभागः। असौ नेशनल मिशन ओन् एजुकेशन थ्रौघ आईसीटी म्हृद् भारतसर्वकारेण साहाय्यीकृतः। अस्य अधिकज्ञानं spoken-tutorial.org/nmeict-intro इत्यत्र उपलभ्यते। एतत् पाठार्थं घाग नन्दिन्या योगदानं कृतम्। संपर्कार्थं धन्यवादाः।